व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुः माम् आविर्भूयात् अनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति पटले सम्बद्धाः समेऽपि विद्वांसः, जिज्ञासवः छात्राः, सहृदयाः सर्वे सज्जनाः, अथ च एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। सर्वादीनि सर्वनामानि इति सूत्रस्य व्याख्यानं साम्प्रतं वर्तते। अत्र सर्वादिगणे सर्वविश्व उभय डतरडतम् एव रूपेण तत्र प्रातिपदिकानां पाठः वर्तते। तत्र सर्वविश्व इत्यादि ये शब्दाः सन्ति उभशब्दं विहाय तेषां सर्वासु विभक्तिषु वचनेषु च प्रयोगस्य सत्त्वात् तत्र काचित् शंका भाष्यकारेण नोपस्थापिता, किन्तु उभशब्दः नित्यं द्विवचनान्तः वर्तते। द्विवचन विषये तत्र सर्वनामसंज्ञोद्देशकानि यानि कार्याणि तानि न भवन्ति इति कृत्वा अत्र प्रश्नः। यतोहि तत्र स्मै आदेशः, स्मात्, स्मिन् इति आदेशाः तत्र एकवचने भवन्ति। एवं शी इति आदेशः, षूडागमः बहुवचने भवन्ति इति कृत्वा द्विवचने न किमपि कार्यं वर्तते यत् सर्वनाम संज्ञोद्देशकं स्यात् इति धिया इयं जिज्ञासा वर्तते। अथ उभस्य सर्वनामत्वे कोऽर्थः, अर्थात् उभशब्दस्य सर्वादिगणे पाठः किमर्थं वर्तते, किं प्रयोजनं वर्तते तस्य। सर्वनाम संज्ञायाः सत्त्वादपि तदोद्देश्यकस्य कार्यस्य तत्र अभावात्। भाष्यकारः इमं प्रश्नम् उपस्थाय तत्र समादधाति। तत्र च वार्तिककारस्य वार्तिकमस्ति। उभस्य सर्वनामत्वे अकजर्थः, अर्थात् उभशब्दस्य सर्वनाम संज्ञा एतदर्थं क्रियते येन तत्र सर्वनाम्ना अव्ययसर्वनाम्नाम् अकच् प्राकटे इस सूत्रेण तत्र अकच् प्रत्ययस्य विधानं भवेत्। चेत् उभशब्दस्य सर्वनाम संज्ञा न स्यात् तर्हि अकच् प्रत्ययस्य विधानं तत्र न भवितुम् अर्हेत्। तेन उभकौ, उभकाभ्याम् इत्यादि प्रयोगाः तत्र न सिद्ध्यन्ति। एतदर्थम् अत्र उभशब्दस्य पाठः वर्तते इति समाहितवान् कात्यायनः। तस्य व्याख्यानं विदधाति भाष्यकारः। उभस्य सर्वनामत्वे अकजर्थः पाठः क्रियते उभकौ। अत्रापि आक्षेपः भवति, किम् उच्यते अकजर्थ इति, न पुनः अन्यान्यपि सर्वनामकार्याणि, अर्थात् केवलम् अकजर्थः एव एतस्य पाठः वर्तते। सर्वादिगणे सर्वनाम संज्ञोद्देश्यकानि यानि अपराणि च कार्याणि, तदर्थम् एतस्य पाठः कथं न स्वीक्रियते इति पुनः अपि आक्षेपः भवति। तदा समादधाति कात्यायनः, अन्याभावः द्विवचनटाविषयत्वात् अन्येषां सर्वनामकार्याणाम् अभावः, अर्थात् उभशब्दम् उद्दिश्य यानि अन्यानि कार्याणि सर्वनाम संज्ञोद्देश्यकानि तानि न भवन्ति इत्यर्थः। यतोहि अत्र नित्यं द्विवचनान्तः। अत्र कात्यायनः द्विवचनटाविषयत्वात् इत्युक्तवान्। एतस्य व्याख्यानं करोति कैयटः। द्विवचन विषयत्वात् टाप् विषयत्वात् इत्यस्य तात्पर्यम्।
किंतु टाप् विषयत्वम् अपि न द्विवचनात् अन्यत्र बोद्धव्यम्। अर्थात टाप् विषयत्वम् तादृशं तत्र अपूर्वविधानं नास्ति। यतोहि द्विवचनात् अन्यत्र बोद्धव्यम् उत्तरोक्तम्। तत्र उभादुदात्तो नित्यम् इत्यत्र नित्य ग्रहणस्य इदं प्रयोजनं वृत्ति विषये उभशब्दस्य प्रयोगो मा भूत्। उभय शब्दस्य यथा स्यात् इति उभय पुत्र इत्यादि भवति। एवं उभादुदात्तो नित्यम् इति सूत्रे भाष्यकारः व्याख्यातवान्। तेन ज्ञायते टवादि यत् कार्यं तदपि उभशब्दात् न भवति, अपितु अत्र परन्तु टाप् कार्यं भवति यदि स्त्रीत्वपेक्षायां तत्र उभे इति भवति, अतः टाप् इत्यस्यापि विधानं कर्तुं शक्यते अत्र। परन्तु एवं समाधानम् अत्र दत्तं वर्तते। द्विदण्डादिभ्यश्च इत्यत्र निपातनात् उभाबाहुः इत्यादयः साधवः एवं रूपेण अपि भाष्यकारस्य उक्तिः वर्तते। एतस्मिन् विषये नागेशभट्टः तत्र सम्पादयति। एवं च उभशब्दः केवल द्विवचन विषयः टाप् सहित द्विवचन विषयो वा एवं रूपेण व्याख्यानं विदधाति। टाप् ग्रहणम् अनुवाद मात्रं न पूर्वम् इति तात्पर्यम्। अर्थात द्विवचन विशिष्टः यः उभशब्दः तस्मादेव टाप् भवति इति तात्पर्यम्। तेन तत्र विचारयता प्रयोगोऽपि तथा उभे बालिके एवं रूपेण प्रयोगः भवति। तद् द्विवचनान्तः यः उभशब्दः तस्मादेव तत्र टाप् भवति तात्पर्यम्। अत्र द्विवचन टाप् विषयत्वात् यत् उक्तिः वर्तते प्रयोजनत्वेन, तस्य किं तात्पर्यम्? नागेशभट्टः यथा प्रतिपाद्यते, वस्तुतः अत्र द्विवचन नित्यं द्विवचनान्तः उभशब्दः, तेन द्विवचनान्तात् उभशब्दात् सर्वनाम संज्ञायां जातायामपि सर्वनाम संज्ञोद्देश्यकानि यानि कार्याणि तानि सामान्यानि कार्याणि न भवन्ति। केवलम् अकच् प्रत्ययस्य विधानं सर्वनाम संज्ञकत्वात् भवितुमर्हति इति कृत्वा अत्र तादृश व्यवहारः सञ्जातः। अपि च तत्र अकच् प्रत्यय विशिष्टस्यापि उभशब्दस्य द्विवचनान्तता एव भवति, अथ च टाप् प्रत्ययोऽपि भवितुमर्हति। अत्र प्रश्नः भवति, अन्यानि सर्वनाम कार्याणि एकवचन बहुवचनेषु उच्यन्ते। उभशब्दायां द्विवचन टाप् विषयः, अर्थात् द्विवचनत्वात् टाप् विषयत्वात् अन्यत् किमपि कार्यं न भवति। कथं? भाष्यकारः प्रतिपादयति, अन्यानि सर्वनाम कार्याणि एकवचन द्विबहुवचनेषु उच्यन्ते। यथा पूर्वमस्माभिः उक्तं, सर्वनाम्ना स्मै, ngसिगस्मात् अस्मिनौ, एवं तत्र जसा शी, आम् सर्वनाम्ना सुट्, एवं भूतानि यानि कार्याणि तानि यत् एकवचनेषु भवन्ति बहुवचनेषु च भवन्ति सर्वासु विभक्तिषु। द्विवचने विषये न कान्यपि कार्याणि सन्ति समाद्धेतोः तत्र संज्ञा प्रयोजनत्वाभावः सिद्धेति इति कृत्वा उभयशब्दस्य सर्वनामकजर्थः इत्युक्तिः वर्तते कात्यायने, तथा व्याख्यानं भाष्यकारस्य विद्यते। अत्र पुनः तत्र भाष्यकारः आक्षिपति, यदा पुनः उभशब्दः द्विवचन टाप् विषयः क इदानीम् अस्ति अन्यत्र भवति, कदि क इदानीम् अस्य अन्यत्र भवति। यदा उभशब्दः द्विवचनान्तः नित्य भवति, टाप् विषयः तस्य प्रयोजनं वर्तते। उभशब्दस्य अर्थप्रतिपादकः कः शब्दः एवं भूतः अन्यत्र वर्तते, तस्य अन्यत्र प्रयोगः भवितुमर्हति। एतेषां विषये कात्यायनः वदति उभयोन्यत्रेति। उभय शब्दः अस्य अन्यत्र भवति, अर्थात एक वचन विषये बहुवचन विषये
उभय शब्दस्य प्रयोगः अन्यत्र भवति। यतोहि अत्र उभय शब्दस्य उपशब्दादेव तत्र उभे अवयवे उभौ अवयवौ यस्य सः उभयः अथवा उभौ अवयवौ येषां ते उभये अत्र उपशब्दात् अयच प्रत्यय कृते सति उभय शब्दः निष्पद्यते। उभयोन्यत्र इति सूत्रेण अत्र तत्कार्यं क्रियते। एवं एतस्य तादृशः प्रयोगः कृतः वर्तते। नागेशभट्टः उभयोन्यत्रेति इति वार्तिके सम्यक् व्याख्यानं विदधाति। सः कथयति द्विवचन विषयत्वाभाव संभावनायाम् इति भावः। यतो उभय शब्दस्य द्विवचने प्रयोगः नास्ति, उभय शब्दस्य द्विवचनं नास्ति इति सिद्धान्तकौमुद्यामपि उक्तं वर्तते। लुग् विषये लुका विषयस्यैव अपहारात् न दोषः, संभावना निवेशाच्च उभयस्य पाठाभावेऽपि उभयतः इत्यादि सिद्धि। एवं उभय शब्दाद् उभयतः सर्वतः एवं रूपेण तत्र प्रयोगः भवति। अन्यथा उभात् तस्सिलादेः कर्तुं शक्यता द्विवचनस्य लुगभावेन तद्विषयैव सत्त्वेन अयजानापत्तौ उभयतः इत्याद्य सिद्धिः एवं रूपेण प्रतिपादितम्। स्वकीयं मतं तत्र प्रस्तौति नागेशभट्टः। मम तु यदि अत्र तस्सिलादि स्यात् तर्हि लुगपि स्यात् इति संभावनायां विषयाभाव संभावनायाम् अस्त्येव इति न दोषः। एतद् इदमेव ध्वनयितुं विषयपदम् उपात्तम्। तत्र वार्तिके उभय शब्देन स्वार्थिक अयजन्तस्य अव्यर्थक अयजन्तस्य च ग्रहणम्। उभयोन्यत्र अत्र उभय शब्देन स्वार्थिकः यः अयच् प्रत्ययः सोऽपि गृह्यते, अवयवार्थकः यः अयच् प्रत्ययः सोऽपि गृह्यते। उभयोः ग्रहणं भवति इति उभयेति इति प्रतीके नागेशभट्टः प्रतिपादयति। एवं अत्र एकवचन विषये उभय शब्दस्य प्रयोगः भवति। तस्मादेव तद्धित विषयकाः ये प्रत्ययाः तेऽपि भवन्ति उभय शब्दमादाय उभयतः उभयत्र एवं रूपेण तत्र प्रयोगः भवन्ति। उभ शब्दात् उभत्र इति न भवति, उभतः इति न भवति, अपि तु उभय शब्दादेव सर्वे प्रत्ययाः विधीयन्ते। एवं उभयोन्यत्र इत्यस्य तात्पर्यं भवति। अत्र पुनः प्रश्नः भवति यत् उभ शब्दात् तत्र अयच प्रत्यय कृते सति उभकौ उभके इत्यादि प्रयोगाः भवितुमर्हन्ति। तथैव क प्रत्यय कृते सप्त्यपि भवितुमर्हन्ति। तर्हि अत्र क प्रत्ययेनापि उभकौ उभके इत्यादि प्रयोगाणां सिद्धेः सत्वात् अकजर्थम एतस्य प्रयोगस्य तत्र उभय शब्दस्य पाठः इति न रोचते। उभय शब्दस्य पाठः एव न करणीयः सर्वनाम संज्ञोद्देश्यक कार्याणाम् अभावात् इति कश्चन प्रश्नः भवितुमर्हति। यतोहि प्रयोगस्य यादृशं स्वरूपम् उभौ उभकौ इति वा अथवा उभे उभके इति वा प्रयोगः वर्तते, तस्य प्रयोगसिद्धि कप्रत्ययेनापि तत्र भवितुमर्हति। किमर्थम् अत्र अकच प्रत्ययार्थम् एतस्य पाठस्य विचारः इति मत्वा अत्र प्रश्नः भवति किञ्च स्यात् यदि अत्र अकज न स्यात्। समाधानं वदति भाष्यकारः कः प्रसज्येत अर्थात् क प्रत्ययस्य विधानं स्यात्। तो प्रश्नः भवत्येव यतोहि रूप विधान विषये विशेषाभावात् कः प्रत्ययो वा भवतु अकच प्रत्ययो वा भवतु उभकौ उभके इत्यादि रूपाणां सिद्धिः तु भवत्येव। क प्रत्ययस्य तादृश रूप सिद्धिः, अकच प्रत्यय कृते सत्यपि तादृश रूप सिद्धिः। तर्हि कः भेदः, कश्चेदानीं काकचोर भेद विशेषः इति प्रश्नः। अत्र कश्चन कथयेत् यतोहि अकच प्रत्ययः कथयति चित् चितः इत्यनेन अन्तोदात्तः स्यात्।
तत्र एवं नास्ति, यतोहि क प्रत्ययः उदात्तः भवति। तो क प्रत्यये कृते सत्यपि उभक शब्दः अन्तोदात्तः स्यात्। चितः इति अकच प्रत्यये कृते सति चितः इत्यनेन अन्तोदात्तः स्यात्। तो रूपे भेदः नास्ति, स्वरेपि भेदः नास्ति। कश्चन कथयति अवग्रहः अत्र भवितुमर्हेत्, तर्हि अवग्रहस्य कश्चन आदरः नास्ति, यतोहि तत्र भाष्यकारेण उपादितं न हि लक्षणेन पदकाराः अनुवर्त्याः एवं रूपेण विचारः भवति। तर्हि भेदस्य अभावात् कथम् एवं भूतः विचारः। भाष्यकारः समाददाति उपशब्दोऽयं द्विवचनटाप् विषयः इत्युक्तम्। तत्र अकचि सति अकचः तन्मध्यपतितत्वात् शक्यते तद्वक्तुं द्विवचन परो अयम् इति। के पुनः सति नायं द्विवचन परः स्यात्, तत्र द्विवचन परता वक्तव्या। अर्थात यदा उपशब्दात् अकच प्रत्ययः क्रियते तो अव्ययश्रावणान् अकच प्राकटे इस सूत्रेण टेः प्राक् अकच प्रत्ययस्य विधानं जायते। तेन उभ अकच अ इत्यवस्थायाम् अत्र अकच इत्यत्र चकारस्य क घटकस्य अकारस्य लोपे सति वर्णसम्मेलने उभक इति रूपं निष्पद्यते। द्विवचनत्वा यदा औ प्रत्ययः भवति तदा अकच प्रत्ययस्य प्रकृतिग्रहणेनैव ग्रहणं भवति। यतोहि तत्र परिभाषा वर्तते तन्मध्यपतिता तद्ग्रहणेन गृह्यते। तो अत्र उभ मध्यपतितः अकच प्रत्ययः उभग्रहणेन गृह्यते इति कृत्वा प्रकृतेः परः एव प्रत्ययः औ प्रत्ययः भवति, अतः द्विवचन परता तस्य निष्पद्यते। क प्रत्ययः चेत् क्रियते तर्हि पूर्व उभ इति तत्र प्रकृतिः क इति प्रत्ययः उभक इति स्वरूपं भवति। तत्र औ प्रत्ययः क इति प्रत्ययात् परः भवति, न तु उभक तत्र सर्वर्ण उभ इति शब्दात् परः भवति इति तत्र भेदः। अतएव प्रतिपादयति उपशब्दोऽयं द्विवचनटाप् विषयः। तत्र अकचि सति अकचः तन्मध्यपतितत्वात् शक्यते तद्वक्तुं द्विवचन परः अयम् इति वक्तुं शक्यते। द्विवचनं परं यस्मात् द्विवचन परः। के पुनः सति नायं द्विवचन परः स्यात्। के पुनः अर्थात के प्रत्यये परे, के प्रत्यये विहिते सति पुनः अत्र अयम् उभ शब्दः या उभक शब्दः द्विवचन परः न स्यात्। तो द्विवचन तत्र द्विवचन परता वक्तव्या। तो द्विवचन परता तदैव भवितुमर्हति यदा अकच प्रत्ययः क्रियते, अन्यथा न भवितुमर्हति। पुनः भाष्यकारः एतस्मिन् विषये तत्र किञ्चित् विचारयति। यथैव तर्हि के सति नायं द्विवचन परः एवं आपि सति नायं द्विवचन परः स्यात्, तत्र द्विवचन परता वक्तव्या। यथा के प्रत्यये सति अयम् उभक शब्दः द्विवचन परः न भवति, एवं यदा टाप् क्रियते, टाप् तत्र टापि सवर्ण अनुबन्धलोपे सवर्ण दीर्घे कृते सति उभा इति भवति। अनन्तरम् औ इति प्रत्ययः अत्र औङाशीतिषि आदेशे अनुबन्धलोपे गुणे कृते सति उभे इति भवति, उभके इति भवति। अत्रापि या उभे इति भवति। अत्रापि आपि सत्यपि अयं द्विवचन परः उभ शब्दः न भवति, तत्र द्विवचन परता वक्तव्या। तत्र कथम् एतस्य विचारः स्यात्, तदा उच्यते। भाष्यकारः एतस्य समाधानं विदधाति। अवचनात् आपि तत्परिविज्ञानम्, अर्थात अंतरेणापि वचनम आपि द्विवचन परो अयम भविष्यति। तो अवचनादपि तत्परिविज्ञानम्, अर्थात अंतरेणापि वचनम, अर्थात यद्यपि किमपि वचनं नास्ति येन आपि परेपि द्विवचन परता भवेत्, तथापि द्विवचन परोऽयं भविष्यति। कथम्? तत्र कैयटः प्रतिपादयति स्वार्थिकत्वात् आपः उभार्थस्य अहानात् आपि सिद्धा द्विवचन परता। तात्पर्यं किम्?
अर्थात टाप प्रत्ययः केवलं स्वार्थमेव बोधयति। यतोहि अजाद्यतष्टापि सूत्रेण स्त्री अर्थे द्वेत्ये तत्र तस्मात् आदन्तात् प्रातिपदिकात् टाप् प्रत्ययः भवति। तर्हि स्त्र्यर्थः तत्र उभशब्दस्यैव अर्थः भवति, न तु तत्र टाप् प्रत्ययस्य। टाप् प्रत्ययः तस्य द्योतकः वर्तते स्त्र्यर्थस्य। अतः टाप् प्रत्ययः वस्तुतः स्वार्थिकः। स्वार्थिकत्वात् तस्मात् परः या विभक्ति औ इति विभक्ति वर्तते परा, तत्र तस्यापि आप्रत्ययस्य उभार्थः एव, तो उभार्थस्य हानिर्न भवति। अतः द्विवचन परता उभे इत्यत्रापि सिद्ध्यत्येव। प्रश्नः भवति अवचनादपि तत्पर विज्ञानमिति यत् वार्तिकम् अत्र वार्तिककारेण सम्पादितं कथितं, तत् किम् एतद् वार्तिकं तथा विधानार्थं वक्तव्यं वा, किं वक्तव्यमेतत्? भाष्यकारः कथयति नहि। तर्हि कथम् अनुच्यमानं गंस्यते? अर्थात् यदा किमपि वचनं नास्ति तर्हि अन्तरेण वचनम् अपि द्विवचन परोऽयं भविष्यति इति कथनस्य पुष्टिः कथं भवितुमर्हति? कथम् अनुच्यमानं गंस्यते? भाष्यकारः समादधाति एकादेशे कृते द्विवचन परो अयम् अंतवद्भावेन, अंतादिवद्भावेन। तथा एकादेशः भवति उभे इत्यत्र, उभा इत्यत्र, तदा तत्र प्रकृतिः आरोप्यते अंतादिवच्च इति सूत्रेण। तेन अत्र द्विवचन परः अयं भवति अंतवद्भावेन एवं तत्र समाधानं दत्तवान्। अत्रापि भाष्यकारः कथयति अवचनादापि तत्परविज्ञानं चेत् केऽपि तुल्यम्। अर्थात यदा वचनं विनैव आपि अर्थात टाप् प्रत्यये सति अन्तादिवच्च इत्यनेन तत्र प्रकृतित्वम् आरोप्य द्विवचन परत्वं ज्ञायते। आप इति यद् वर्तते, तो आप इति प्रत्ययः तत्र स्वार्थिकः एवं भवतः कथनं वर्तते। तो केऽपि अन्तरेण वचन द्विवचन परः भविष्यति, अर्थात क प्रत्ययः स्वार्थिकः, सोऽपि प्रकृत्यर्थं कथयति। तर्हि यथा वचनं विनैव आपि सत्यं द्विवचन परता भवितुमर्हति, क प्रत्ययस्यापि तत्र स्वार्थबोधकत्वात् तत्र वचनं विना अन्तरेण वचनं अर्थात वचनं विनैव द्विवचन परता अत्रापि भविष्यति। भाष्यकारः पृच्छति कथं भवितुमर्हति? तदा तथैव समाधाः स्वार्थिकाः प्रत्ययाः प्रकृतितः अविशिष्टाः भवन्ति। अर्थात् स्वार्थिकाः प्रत्ययाः ये भवन्ति ते प्रकृतितः भिन्नाः न भवन्ति। अर्थात् प्रत्ययानां तेषां भिन्नः कश्चन अर्थः प्रकृति विरुद्धः नास्ति। प्रकृत्यर्थः एव स्वं स्वार्थिक इत्यस्य स्वार्थे भवाः स्वार्थिकः, स्वार्थानां प्रकृत्यर्थः। तो प्रकृत्यर्थे भवाः स्वार्थे भवाः प्रकृत्यर्थे भवाः स्वार्थिकाः। तो प्रकृत्यर्थः एव प्रत्ययार्थः। तो प्रकृतः अविशिष्टा भवन्ति, प्रकृत्यर्थतः भिन्नः अर्थः तेषां नास्ति इति कृत्वा प्रकृतिग्रहणेन स्वार्थिकानां ग्रहणं भवति। फलतः उभका इत्यत्रापि उभको इति शब्दादपि परा यः औ प्रत्ययः सः तत्र भवितुमर्हति, द्विवचनपरत्वं तत्र स्थातुं शक्यते। फलतः अत्रापि कश्चन न दोषः इति प्रतिपादयति। तो अनेन किम् आयातम्? अनेन ज्ञायते उभशब्दस्य पाठः सर्वादिगणे उचितः नास्ति। उभशब्दस्य पाठस्य सर्वादिगणे पाठस्य प्रत्याख्यानं भवति अनेन विवेचनेन। अर्थात क प्रत्यये कृतेपि
तस्य समाधानं भवितुमर्हति। अनेन प्रत्याख्यानं भवति उभशब्दस्य अत्र पाठस्य। एवं प्रत्याख्यात तत्र एवं तत्र प्रतिपादयति कैयटः। एवं प्रत्याख्यातः अगजर्थो उभशब्दस्य पाठः सर्वनाम तृतीय षष्ठी तृतीयार्थः पाठ इति केचित् निमित्त कारण हेतु सर्वासां प्रदर्शनिति वचनात् तदतु पाठः न कर्तव्यः इत्यन्ये एवं रूपेण स्वकीयं मतं कैयटः वदति। तद्रीत्या उभशब्दस्य पाठस्य अत्र प्रत्याख्यानं भवति। अत्र कश्चन विचारः करणीयः। यथा भाष्यकारः प्रतिपादयति क प्रत्ययः भवतु नाम तत्र स्वार्थिकः वर्तते, किन्तु प्रकृति भिन्नः सः अस्ति। प्रकृतिस्तु उभ इत्येव, अनन्तरं क प्रत्ययः। तो यद्यपि प्रकृति ग्रहणे तस्य ग्रहणम् अर्थतः भवितुमर्हति, किन्तु शब्दतः न भवितुमर्हति। तत्र उभ इति भिन्नं स्वरूपं, क इति भिन्नं स्वरूपम्। उभ इति प्रकृतिः, क इति प्रत्ययः। तो प्रकृति प्रत्यय विशिष्टः उभक इति शब्दः भवति क प्रत्यय कृते सति। किन्तु यदा अकच प्रत्ययः क्रियते तदा तन्मध्यपरित्तात् तद्ग्रहणेन गृह्ये इति नियमेन अकच प्रत्यान्तस्य उभक इति शब्दस्य अकच प्रत्यान्तस्य वक्तुं शक्यते। तत्र अकच प्रत्यय विशिष्टस्य उभक इति शब्दस्य प्रकृतिग्रहणेन ग्रहणं भवितुमर्हति। अतः अकजर्थः पाठः यः पूर्वं तत्र उक्तः वर्तते तथा भवितुमर्हति। किन्तु केवलं यदा अर्थदृष्ट्या विचारः क्रियते तथा भाष्यकारस्य यत् कथनं तद्रीत्यापि भवितुमर्हति। तो एवं अत्र किं करणीयम्? किमर्थम् अत्र सर्वनाम विषये तस्य पाठः स्वीकरणीयः वा न वा स्वीकरणीयः? अत्र किं स्यात्? अत्र एतस्मिन् विषये विचारः करणीयः। यद्यपि अकजर्थः पाठः कैयटेनापि तत्र अस्वीकृतः, एवमेव नागेशेनापि अकजर्थम् एतस्य पाठस्य प्रत्याख्यानं विहितं वर्तते। तेन उभशब्दस्य पाठः अत्र स्वीकरणीयः वा न वा स्वीकरणीयः इत्यस्मिन् विषये कश्चन विचारः आवश्यकः भवति। यद्यपि यथा अस्माभिः यथा पूर्वं प्रतिपादितं यत् यद्यपि भाष्यकार रीत्या एतस्य पाठस्य आवश्यकता नास्ति। कथं नास्ति? यतोहि तत्र क प्रत्ययस्यापि प्रकृत्यर्थ एव, तर्हि प्रकृत्यर्थत्वे प्रकृत्यर्थविशिष्टत्वं तत्र विद्यते एव इति कृत्वा द्विवचनपरत्वं तत्र भवति। एवं रूपेण तस्य पाठः उभशब्दस्य पाठः सर्वादिगणे प्रत्याख्यातः भवता भाष्यकारेण अपि च नागे तत्र कैयटेन तत्र कात्यायनेन। तर्हि अत्र किं करणीयं? पाठः स्वीकरणीयः वा न वा स्वीकरणीयः? किम् एतस्मिन् विषये अन्येषां तत्र आचार्याणां विचारः वर्तते। एतस्मिन् विषयेपि किमपि चिन्तनं करणीयं वर्तते। यथा अस्माभिः उक्तं यद्यपि क प्रत्ययः तत्र प्रकृत्यर्थत्वेन वर्तते, तेन द्विवचनपरत्वं भवति, किन्तु यदा सम्यक्तया विचार्यते तदा क प्रत्ययस्य स्थितिः पृथक्तया वर्तते एव।
किन्तु अकच् प्रत्यये सति तादृशी स्थितिर् नास्ति। तन्मध्यपतितत्वेन प्रकृतित्वेनैव तस्य उभयशब्दस्य ग्रहणं भवति। अनया दृष्ट्या अकजर्थम् उभयशब्दस्यापि पाठः सर्वादिगणे आवश्यकः भवति इति वक्तुं शक्यते। एवं तादृशः विचारः कर्तुं शक्यते। यद्यपि सर्वेपि अन्ये ये आचार्याः सन्ति ते एतस्मिन् विषये किमपि न वदन्ति। अर्थात् उशब्दस्य तत्र पाठं तत्र खण्डयन्त्येव, अर्थात् प्रत्याख्यायन्ति। किन्तु मद्दृष्ट्या एतत् प्रतीयते, यतोहि भगवता भाष्यकारस्य या प्रतिज्ञा वर्तते अत्र पदमपि तत्र अनर्थकं नास्ति। किम् इतः सूत्रेण इति यत् स्वरूपं वर्तते तद्रीत्या इत्थं वक्तुं शक्यते। यद्यपि एतत् सूत्रं नास्ति, अपि तु गणपाठः वर्तते। तो गणपाठे एतस्य प्रयोजनं तथा प्रत्याख्यानं भवितुम् अर्हति इति वक्तुं शक्यते। तथापि गणपाठोऽपि भगवता सूत्रकारस्यैव अस्ति। तो तद्रीत्या सामान्य सूत्रविषये यत् स्वरूपम् अस्ति तत् स्वरूपम् तत्रापि वर्तते इति कृत्वा एतस्य प्रत्याख्यानम् उचितं नास्ति इति वक्तुं शक्यते। इत्थम् एतस्य सूत्रस्य सर्वादीन सर्वनामानि इति सूत्रस्य प्रत्याख्यानं तत्र विचारः भवति। एवम् अत्र विचारः कर्तुं शक्यते। अत्र पुनः अत्र अग्रे सूत्रमस्ति तत्र भवत शब्दस्य पाठस्य विचारः वर्तते। अथ भवतः सर्वनामत्वे कानि प्रयोजनानि। उपशब्दस्य, यतोहि भवत शब्दस्य सर्वनाम संज्ञायां जातायां सर्वनाम संज्ञकोद्देश्यकं किमपि कार्यं भवतः शब्दात् न भवन्ति। तर्हि किं प्रयोजनम् एतस्य वर्तते। अत्र भाष्यकारः एतस्य विषये वदति। तत्र इत्थमपि ज्ञातव्यं भवत शब्दस्य सर्वादिगणे पाठस्य प्रयोजन विषये विचार विषये कात्यायनः न किमपि उक्तवान्। भाष्यकारः एव स्वयं विचारयति। अथ भवतः सर्वनामत्वे कानि प्रयोजनानि। अत्र भाष्यकारः तत्र प्रयोजनं भवति भवतः अकच्छेषत्वानि प्रयोजनानि। अर्थात् अकच् प्रत्ययः प्रयोजनं, शेषः अर्थात् तत्र एकशेषः प्रयोजनं, आत्मं च प्रयोजनम्। अत्र एवं भूतानि त्रीणि प्रयोजनानि अत्र दत्तानि। तेषाम् उदाहरणमपि दत्तम्। अकच् भवकान्, शेषः स च भवांश्च इति भवन्तौ, आत्मं भवादृक्। एवं रूपेण अत्र विचारः सञ्जातः। तत्र सर्वनाम संज्ञायां जातायाम् अत्र अकच् प्रत्ययः भवति। स अभ्यसराम्नाम् अकच् प्राक्टेः इति सूत्रेण तत्तु जातमेव, विचारः सञ्जातः। एवमेव अत्र सर्वनाम संज्ञा यदा भवति तदा अत्र सर्वनाम संज्ञायां जातायां त्यदादीनि सर्वैर्नित्यम् इति सूत्रेण अत्र एकशेषः अपि भवति। तदा अत्र भवत शब्दस्यापि तत्र, यतोहि तत्र भवत शब्दस्य यद्यपि तदादिगणे तथा पाठः न स्वीक्रियते द्विपर्यन्तानामेष्टि इति रूपेण, तथापि अत्र एवं रूपेण अत्र भाष्यकारस्य कथनं वर्तते। अतः अत्र तथा प्रयोजनम् अत्र दत्तं वर्तते। स च भवांश्च इति भवन्तौ एवं रूपेण अत्र विचारः कृतः वर्तते। एवं
अत्र आत्मं, तो आत्मविषयेपि तादृशं प्रयोजनं यतो हि सर्वनाम संज्ञा भवति, तो सर्वनाम संज्ञायां जातायां तत् सर्वनाम संज्ञकानां यत्र आत्मं विधीयते तेन अत्रापि आत्मं भवति, तेन भवादृक् इत्यादि प्रयोगाः भवन्ति। तो अत्र शेषः इति विषये पाठे त्यदादित्वात् शेषो भवति इति उक्तं वर्तते। तो तदादीन् सर्वैर्नित्यं, यद्यपि त्यदादीनामः इति सूत्रविषये द्विपर्यन्तानां व्यष्टीकृतं वर्तते, किन्तु तदादीन् सर्वैर्नित्यम् इति सूत्रविषये एतादृशं नास्ति इति प्रतीयते। तेन तदादीन् सर्वैर्नित्यम् इति सूत्रेण एकशेषः भवितुमर्हति। तो सर्वैः सहोक्तौ त्यदादीन् नित्यं शिष्यन्ते, स च देवदत्तश्च यथा तौ इति भवति, अतः स च भावांश्च इति भवन्तौ इति परस्य शेषत्वं जायते। एवं रूपेण तत्र समाधानं कृतं कैयटेनापि। अत्र प्रश्नः भवति, एतत् परिगणनं यद् वर्तते तत् किं परिगणनमेव अथवा उदाहरणमात्रमेव वर्तते? किं पुनरिदं परिगणनम् आहुष्यत् उदाहरणमात्रम्? भाष्यकारः समाधाति उदाहरणमात्रम् इत्याह। तृतीयादयोऽपि हि इष्यन्ते, सर्वनामस्तृतीया च इति सूत्रेण अत्रापि विभक्तिविधानं भवति। भवता हेतुना, भवता हेतोः एवं रूपेण तृतीया विभक्तेः विधानमपि भवति सर्वनाम संज्ञायां जातायां। तो अनेन ज्ञायते यत् भवत् शब्दस्य पाठस्य प्रयोजनमस्ति। तत्र अकच विधानमपि प्रयोजनम्, एक शेषः प्रयोजनम्, आत्ममपि प्रयोजनम्, सर्वनामस्तृतीया च इति सूत्रेण तृतीया विधानमपि प्रयोजनं भवितुमर्हति। अतः एतस्य पाठस्य प्रत्याख्यानम् अत्र नास्ति। एवं अत्र विचारः कृतः वर्तते। अनन्तरं तत्र विभाषा दिक् समासे बहुव्रीह्यौ इति सूत्रं वर्तते। विभाषा दिक् समासे बहुव्रीह्यौ इति सूत्रं तत्र बहुव्रीहि विषये, दिक् समास विषये तत्र सर्वनाम संज्ञां विदधाति। तस्मिन् विषये अत्र किञ्चित् विचारः क्रियते। स च विचारः कीदृशः अत्र उच्यते। अत्र विचारः भवति यत् विभाषा दिक् समासे बहुव्रीह्यौ कथयामि तावत्। विभाषा दिक् समासे बहुव्रीह्यौ इति सूत्रं यद् वर्तते तत् एतत् सूत्रं विकल्पेन दिक् समास विषये यथा वर्णाश्रमे तरः, वर्णाश्रमे तरे एवं रूपेण तत्र प्रयोगाः भवन्ति बहुव्रीहि विषये, तेषां प्रयोगाणां सिद्धये एतत् सूत्रं वर्तते। एतस्मिन् विषये विचारः वर्तते। अत्र किमर्थं दिग्ग्रहणं, किमर्थं दिग्ग्रहणम् अत्र किमर्थं वर्तते? अत्र भाष्यकारः कथयति, न बहुव्रीहि इति प्रतिषेधं वक्ष्यते, तत्र न ज्ञायते को विभाषा को प्रतिषेधः,
दिग्ग्रहणे पुनः क्रियमाणे न दोषो भवति दिगुपदिष्टे विभाषा अन्यत्र प्रतिषेधः न बहुव्रीहि इति प्रतिषेधं वक्षति तत्र न ज्ञायते को विभाषा को प्रतिषेधः अर्थात बहुव्रीहि विषये न बहुव्रीहि इति सूत्रेण तत्र निषेधः जायते तत् सर्वनाम संज्ञा बहुव्रीहि विषये सर्वनाम संज्ञा निषेधः भवति तत्र यदा तत्र न ज्ञायते को विभाषा भवति को प्रतिषेधः भवति यतो हि सामान्येन बहुव्रीहि तत्र सर्वनाम संज्ञा निषेधः प्राप्यते किन्तु दिक् समासे बहुव्रीहौ तत्र वैकल्पिकी प्रवृत्ति जायते अन्यत्र निषेधः भवति अनेन ज्ञानं जायते इति कृत्वा अत्र दिग्ग्रहणस्य प्रयोजनम् इत्थं वर्तते दिग्ग्रहणे पुनः क्रियमाणे तत्र दोषः न भवति दिगुपदिष्टे विभासः अन्यत्र उपदेशः तो एवं अत्र विचारः सञ्जातः पुनः प्रश्नः भवति अथ समास ग्रहणं किमर्थं समास ग्रहणस्य का आवश्यकता तो समासे समासः यो बहुव्रीहि तत्र यथा स्यात् बहुव्रीहिवद्भावेन यो बहुव्रीहि तत्र मा भूत् यथा दक्षिण दक्षिणस्य अर्थात यत्र बहुव्रीहि समासः दिक् समासः यत्र बहुव्रीहि समासः वर्तते तत्रैव अनेन सूत्रेण सर्वनाम संज्ञा विधानं स्यात् यत्र क्वचित् बहुव्रीहिवद्भावः वर्तते तत्र न स्यात् दक्षिण दक्षिणस्य इत्यत्र आवाधिच इत्यनेन द्विर्वचन बहुव्रीहिवद्भावौ अत्र भवतः समाध्येतो अत्र एतस्य प्रवृत्तिर् न स्यात् एतदर्थम् अत्र एतस्य ग्रहणं वर्तते पुनः प्रश्नः भवति अथ बहुव्रीहि ग्रहणं किमर्थं तदा तत्र भाष्यकारः कथयति बहुव्रीहि ग्रहणाभावे दिक् समासः तत्र द्वन्द्वेपि भवति तो द्वन्द्वे मा भूत् यथा दक्षिणोत्तर पूर्वाणां तो दक्षिणोत्तर पूर्वाणाम् अत्र इतरेतर द्वन्द्वः अत्रापि दिक् समासः किन्तु अयं समासः द्वन्द्व समासः वर्तते न तु बहुव्रीहि समासः चेत् बहुव्रीहि ग्रहणं न स्यात् एतेषाम् अत्र एतस्यापि शब्दस्य दक्षिण पूर्वोत्तरायण इति शब्दस्यापि सर्वनाम संज्ञा स्यात् तेन सुडागमे सति दक्षिणोत्तर पूर्वेषाम् इति रूपं स्यात् न दक्षिणोत्तर पूर्वाणाम् इति एतदर्थम् एतस्य प्रयोजनं वर्तते अत्र भाष्यकारः कथयति नैतदस्ति प्रयोजनम् अर्थात् बहुव्रीहि गणस्य एतत् प्रयोजनं नास्ति कथं द्वन्द्वे च इति प्रतिषेधः भविष्यति द्वन्द्वे च इति सूत्रं यद् वर्तते तत् सर्वनाम संज्ञायाः प्रतिषेधं वक्ति तेन अत्र द्वन्द्वे च इति सूत्रे प्रतिषेधः स्यात् अतः अत्र दोषः न भवेत् तदा उच्यते न प्राप्ते प्रतिषेधे इयं विभाषा आरभ्यते सा यथैव न बहुव्रीहित्यस्य प्रतिषेधं बाधते एवं द्वन्द्वे च इत्येतमपि बाधेत तात्पर्यं किम् सूत्रकारः जानाति बहुव्रीहि विषये सर्वनाम संज्ञायाः निषेधः भवति न बहुव्रीहो इति सूत्रेण एवं द्वन्द्व विषये द्वन्द्वे च इति सूत्रेण निषेधः भवति एतत् सर्वं जानन्नपि सूत्रकारः विभाषा दिक् समासे बहुव्रीहौ इति सूत्रम् उपदिशति तेन ज्ञायते यत् विभाषा दिक् समासे बहुव्रीहौ इति सूत्रं यथा तत्र न बहुव्रीहि इत्यस्य प्रतिषेधं बाधते तथैव द्वन्द्वे च इति सूत्रस्यापि बाधकं स्यात् तत्र न बाधते किं न बाधते तदा भाष्यकारः कथयति न बाधते किं कारणं येन न प्राप्ते तस्य बाधनं भवति न च अप्राप्ते अर्थात् विभाषा दिक् समासे बहुव्रीहौ इति सूत्रं तत्र बहुव्रीहि शब्दः तत्र वर्तते तो बहुव्रीहि शब्दस्य सत्वात् न बहुव्रीहौ तत्र एतस्य अवश्य प्राप्तौ दिक् समास विभाषा दिक् समासे बहुव्रीहौ न बहुव्रीहौ इत्यस्यैव बाधकं स्यात् द्वन्द्वे च इत्यस्य बाधकं न स्यात् अतः भाष्यकारः कथयति न च अप्राप्ते न बहुव्रीहि इत्येतस्मिन् प्रतिषेधे इयं विभाषा आरभ्यते द्वन्द्वे च इत्यस्य पुनः प्राप्ते च अप्राप्ते च द्वन्द्वे च इत्यस्य तस्मिन् पुनः प्राप्ते अप्राप्ते च आरभ्यते अतः एतस्य बाधकं न स्यात्
अथवा एवमपि स्यात् पुरस्तात् अपवादः अनन्तरान् विधीन् बाधन्ते नोत्तरान्। तो विभाषा दिक् समासे बहुव्रीह्यौ इत्यस्मात् अनन्तरं सूत्रं वर्तते न बहुव्रीह्यौ इति सूत्रम् एतस्य विबाधकं स्यात्। द्वन्द्वे च सूत्रं न बहुव्रीहि इत्यस्य अनन्तरं पठितं वर्तते, तर्हि कथम् एतस्य बाधकं स्यात्? न बहुव्रीह्यौ इत्येतं प्रतिषेधं बाधिष्यते, द्वन्द्वे च इत्येतं प्रतिषेधं न बाधिष्यते इति तत्र भाष्यकारः प्रतिपादयति। एतस्य पुनः तत्र अनन्तरमपि बाधकं भवति। अथवा इदं तावत् अयं प्रष्टव्यः इह कस्मान् न भवति या पूर्वा सोत्तरा अस्य उन्मुग्धस्य सोऽयं पूर्वोत्तर उन्मुग्धः तस्मै पूर्वोत्तराय देहि इति। अत्र कथं न भवति? तदा उच्यते लक्षण प्रतिपदोक्तो प्रतिपदोक्तस्य ग्रहणम् इति रीत्या अत्र पूर्वोत्तर शब्दः यतो हि अत्र लाक्षणिकः वर्तते, अतः प्रतिपदोक्तस्य अभावात् अत्र एतस्य प्रवृत्तिर्न भवति सूत्रस्य इति उच्यते। तदा उच्यते यद्देवं नार्थो बहुव्रीहिग्रहणेन, अर्थात यदा इत्थं भवति यदा लक्षण प्रतिपदोक्तस्य ग्रहणम् इति रीत्यैव समाधानम् अत्र कर्तुं शक्यते, तर्हि अत्र बहुव्रीहिग्रहणस्य आवश्यकता नास्ति। यतोहि बहुव्रीहिग्रहणेन तत्र यत् स्वरूपं भवति तदपि लाक्षणिकमेव स्यात्, लाक्षणिक एतस्य प्रवृत्तिरेव न स्यात्, अतः बहुव्रीहिग्रहणस्य प्रयोजनं नास्ति। द्वन्द्वे कस्मात् न भवति? तदा उच्यते लक्षण प्रतिपदोक्तस्य इति नियमादेव न स्यात्। पुनः अत्र प्रयोजनं भाष्यकारः कथयति उत्तरार्थं तर्हि बहुव्रीहिग्रहणं कर्तव्यम्, उत्तरसूत्रे अनुवृत्ति यथा स्यात् तदपि उच्यते न कर्तव्यम्, उत्तरार्थं बहुव्रीहिग्रहणस्य आवश्यकता नास्ति। क्रियते तत्रैव न बहुव्रीह्यौ इति, यतो न बहुव्रीहि सूत्रे तु बहुव्रीहिणं वर्तते एव। तर्हि विभाषा दिक् समासे बहुव्रीह्यौ इति बहुव्रीहिग्रहणस्य प्रयोजनमेव नास्ति। तदा उच्यते द्वितीयं कर्तव्यं बहुव्रीहिरेव यो बहुव्रीहि तत्र यथा स्यात् बहुव्रीहि भावेन यो बहुव्रीहि तत्र भवेत् एकैकस्मै देहि इति तत्र विचारः भवति। अर्थात् यत्र बहुव्रीहि समासः एव बहुव्रीहि शेषो तत्र यत्र शेषो बहुव्रीहि इत्यस्य अधिकारे अनेकमन्य पदार्थे इत्यादि सूत्रैः यदा तत्र बहुव्रीहि समासः भवति तस्य बहुव्रीहि समस्तस्य शब्दस्य ग्रहणं स्यात्। यत्र च बहुव्रीहि समासवद् भावः कर्तते अर्थात् अतिदेशः वर्तते, तो अतिदिष्टः बहुव्रीहि समासः यत्र वर्तते तत्र प्रवृत्तिर्न स्यात्। एतदर्थं न बहुव्रीह्यौ इति सूत्रे बहुव्रीह्यौ इति शब्दस्य अनुवृत्त्यर्थं विभाषा दिक् समासे बहुव्रीह्यौ इति सूत्रे बहुव्रीहिग्रहणम् आवश्यकं वर्तते, तेन एकैकस्मै देहि इत्यपि प्रयोगः सिद्ध्यति। भाष्यकारः कथयति एतदपि नास्ति प्रयोजनं, समासे इति वर्तते तेन बहुव्रीहिं विशेषयिष्यामः। समासो यो बहुव्रीहि, अर्थात अत्र समासे इत्यस्य अधिकारः वर्तते, तो समासे इत्यस्य अधिकारस्य सत्त्वात् अत्र समासे ये बहुव्रीहिः समासो यो बहुव्रीहि एवं रूपेण तत्र ग्रहणं स्यात्। तदर्थमपि विभाषा दिक् समासे बहुव्रीह्यौ इति सूत्रे बहुव्रीहिगणस्य आवश्यकता नास्ति इति प्रतिपादयति। इदं तर्हि प्रयोजनम् अवयवभूतस्यापि बहुव्रीहि प्रतिषेधो यथा स्यात्। अत्र यद् व्याख्यानं भाष्यकारस्य वर्तते तत्र सिद्धान्तभाष्यम् एतत् नास्ति, एकदेशी भाष्यं वर्तते। कथम् एकदेशी विषये तत्र विचारः अग्रे भविष्यति। अत्र अवयवभूतस्य बहुव्रीहि प्रतिषेधो यथा स्यात्, अर्थात् कथम् इह च मा भूत् वस्त्रम् अन्तरं येषां त इमे वस्त्रान्तराः, वसनम् अन्तरं येषां त इमे वसनान्तराः, वस्त्रान्तराश्च वसनान्तराश्च वस्त्रान्तर वसनान्तराः। अत्र यत्र
एवं रूपः कुत्रापि समासः यत्र वर्तते तत्र बहुव्रीहेः प्रतिषेधः स्यात्। एतदर्थं बहुव्रीहिग्रहणं यत् कथनं वर्तते तदपि तत्र भाष्यकारः एतदर्थं बहुव्रीहिग्रहणम् इति सम्पादितं, किन्तु एतत् समाधानम् अत्र न भवति। तो अत्र उपसर्जनप्रतिषेधः वार्तिककारस्य वर्तते, न तु सूत्रकारस्य। तो न बहुव्रीहि इत्यारम्भात् तन्मतेन इदं प्रयोजनम् उक्तं वर्तते इति कैयटः प्रतिपादयति। अत्र एतस्य बहुव्रीहिग्रहणस्य प्रयोजनमस्ति, प्रत्याख्यानं वा भवति, अन्यपि विचारः तत्र आवश्यकः वर्तते। यतो हि भाष्यकारस्य या प्रतिज्ञा पूर्वं कृता वर्तते तद्रीत्या बहुव्रीहिग्रहणमपि आवश्यकं भवितुमर्हति, न वा भवितुमर्हति, अयमपि विचारः आवश्यकः भवति। एतस्मिन् विषये श्वः अयं जनः तत्र प्रतिपादयिष्यति। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।